ॐ नमः शिवाय श्री पार्वती पार्वतीवल्लभाष्टिकं नमो भूतनादं नमो देवदेवं नमः कालकालं नमो दिव्यतेजं नमः कामभस्मं नमश्शान्तशीलं भजे पार्वती पार्वतीवल्लभं नीलकण्ठं सदा तीर्थसिद्धं सदा भक्तरक्षं सदा सैव पूज्यं सदा शुभ्रभस्मम् सदा ध्यानयुक्तं सदा ज्ञानतल्पं भजे पार्वती पार्वतीवल्लभं नीलकण्ठं श्मशानं शयानं महास्थानवासं शरीरं गजानाम सदा चर्मवेष्टम् పిశాచం నిశోచం పశూనాం ప్రతిష్టం భజే పార్వతీ వల్లం ఫణీనాగ ఫణీనాగకంఠే భుజంగానేకం గళేరుండమాలం మహావీరూరం కటివ్యాగ్రచర్మం చితాభస్మలేపం భజే పార్వతీ వల్లభం నీలకం శిరశుద్ధ గంగా శివామభాగం బృహద్దీర్ఘకేషం సదా మాం త్రీనేత్రం ఫగ కణం సదా ఫాళచంద్రం భజే పార్వతీ వల్లభం నీలకం करेशूलधारं महाकष्टनाशं सुरेशं वरेशं महेशं जनेशं धनेशामरेशं ध्वजेशं गिरीशं भजे पार्वती वल्लभं नीलकण्ठम् उदासं सुदासं सुकैलासवासं धरानिर्धरं संस्थितं ह्यातिदेवम् अजाहेमकल्पध्रुमं कल्पसेव्यं भजे पार्वती वल्लभं नीलकण्ठं मुनीनां वरेण्यं गुणं रूपवर्णं द्विजैस्सं पठन्तं शिवं वेदशास्त्रम् अहो दीनवत्सं कृपालं शिवं हि भजे पार्वती वल्लभं नीलकण्ठं सदा भावनादं सदा सेव्यमानं सदा भक्तिदेवं सदा पूज्यमानं मया तीर्थवासं सदा सेव्यमेकं भजे पार्वती वल्लभं नीलकण्ठम् इति श्रीमच्छङ्करयोगीन्द्रविरचितं पार्वतीवल्लभाष्टकम् ॐ नमः शिवाय